दशकं 44 गूढं वसुदेवगिरा कर्तुं ते निष्क्रियस्य संस्कारान् हृद्गतहोरातत्वो गर्गमुनिः त्वद्गृहं विभो गतवान् नन्दोतनन्दितात्मा वृन्दिष्टं मानयन्नमुं यमिनां मन्दस्मितार्द्रमूचे त्वत्संस्कारान् विधातुमुत्सुकधीः यदुवंशाचार्यत्वात् सुनिभृतमिदमार्य कार्यमिति कथयन् गर्गो निर्गतपुलकः चक्रे तव साग्रजस्य नामानि कथमस्य नाम कुर्वे सहस्रनाम्नो अनन्तनाम्नो वा इति नूनं गर्गमुनिः चक्रे तव नाम रहसि विभो कृषिधातुणकाराभ्यां सतानन्दात्मतां किलाभिलपत् जगदगकर्षित्वं वा कथयदृशिः कृष्णनामते व्यतनोत् अन्यांश नामभेदान् व्याकुर्वन्नग्रजे च रामादीन् अतिमानुषानुभावं न्यगतत्वाम् अप्रकाशयन् पित्रे स्नेह्यति यस्तव पुत्रे मुह्यति स न मायिकैः पुनः शोकैः द्रुह्यति यः स तु नश्येत् इत्यवदत्ते महत्त्वं ऋषिवर्यः जेष्यति बहुतरदैत्यान् नेष्यति निजबन्धुलोकममलपदं श्रोष्यति सुविमलकीर्तिरस्येति भवद्विभूतिं ऋषिरूचे अमुनैव सर्वदुर्गं तरितास्तकृतास्तमत्र तिष्ठध्वं हरिरेवेत्यनबिलपन् इत्यादि त्वाम् अवर्णयत् स मुनिः गर्गेद निर्गतेऽस्मिन् नन्दितनन्दादिनन्द्यमानस्त्वं मद्गतमुद्गतकरुणो निर्गमय श्रीमरुत्पुराधीश सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।